दिन्नीनागत अन्य इदानीं न समागतः। ओम नारायणः परो व्यक्तादण्डमव्यक्तसम्भवं मण्डस्यान्तस्तु मे लोकाः सप्तदीपाच्मेदिनी अष्टादशमे दिवाकर जी स्वामीचरण लक्ष्मी तंत्रम मनुष्यतम लक्ष्मी तंत्रम अस्ति। अच्छा अष्टादशमः श्राव्यते भवतः। ॐ यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु। शक्रः नमस्ते पद्मनिलये नमस्ते पद्मसंभवे विदितं वेदितव्यं मे वेदान्तेष्वपि दुर्लभम् ब्रूहि मन्त्रमयं मार्गं निदानं विष्णुवल्लभे यं विज्ञायाचार्येदम् चार्येयम् यं विज्ञाय अर्चयेयं ते दिव्यां मन्त्रमयीं तनुं कुतो मन्त्रसमुत्पत्तिः क्व च मन्त्रः प्रलीयते मन्त्रस्य किं फलं पद्मे केन मध्ये प्रपूज्यते कियदत्यश्च विधायस्य परिमाणं कियत् किल क्षेत्रक्षेत्रज्ञभावश्च कीदृशः परमोऽम्बुजे मन्त्रश्च केन सङ्ग्राह्यः उपदेष्टा च कीदृशः उपासनप्रकारश्च कथम् अस्याब्जसम्भवे उपासनोपयोगी च यावानर्थोऽम्बुजासने सिद्धिसाधनयोगश्च प्रत्ययाश्च तथा तथा योगः स्वाध्याय योगश्च रक्षा योगस्तथैव च कायश्चित्तविधि चैव श्राद्धकल्पस्तथैव च दीक्षा प्रतिष्ठयोः कल्पो यन्त्रकल्पस्तथैव च वेदच्च निखिलं यच्चाप्यदृष्टमुपयुज्यते तब्रूहि तदशेषेण नमस्ते पद्मसंभवे तदैष शिरसा पादौ नतोऽस्मि कमलारुणौ शरणं च प्रपन्नोऽस्मि पङ्कजे त्वमधीः भोः श्रीः कृष्णभारोऽयं मधुरः स्वयोत्कृष्टः पुरन्दरः वाच्यः स्ते प्रीतिसंयोगात् अहमित्येव यः सः पुष्करेक्षणः स्वभावः सर्वभावानां च वासवा विहन्तयावलीतं यत् सत्सदसज्जगति स्थितम्
तल्लक्षणवन्तो ये तदहं त्वे विलीयते विलीनेदम पदद्वीपः प्राप्तैकत्याश्चिदम्बुधिः निस्तरङ्गोदयोऽनन्तो वासुदेवः प्रकाशते पूर्णाहन्तास्मि तस्यैका शक्तिरीश्वरतामयी नित्योदिता सदानन्दः सर्वतः समतां गता सर्वभावसमुद्भूतिः सर्वप्रत्यक्षसम्मतः या येषा प्रतिभा तत्तत्पदार्थक्रमरूषिता उद्धृतेषु पदार्थेषु साहमक्रमशालिनी अवबोधात्मिकाया मे या प्रत्यगवमर्शिता सा स्फुरता महानंदा शब्द ब्रह्मेति गीयते। ये शब्द ब्रह्म त्रैवं परिभाषितम् अवबोधात्मिका या मे प्रत्यगवमर्शितः आमुख्येन स्वयं स्वात्मानम् अहं परमेश्वरस्य भगवतः नारायणस्य या अहमर्थभूता शक्तिः अवबोधात्मिका तस्या या स्फुरत्ता महानंदा स्फुरत्ता तस्य नाम शब्द ब्रह्म। तेन शब्द ब्रह्मण प्रकाशानंद साराहं सर्वमंत्र प्रसूपरा शब्दानां जननी शक्ति हृदयास्तमयोच्छिदा। मम शब्द ब्रह्मात्मक रूपम प्रकाशानंद सारा अहम प्रकाशानंद सारा अस्मि सर्वमंत्र प्रसूपरा। ये तत्र परात्रिशिकायाम् अस्माभिः अधीतं सर्वेषामेव मंत्राणाम् इयं योनि उदाहृता। वो सर्वेषामेव मंत्राणां मंत्र प्रसव भूमि शब्दानां जननी शक्ति हृदयास्तमयोज्झिता। न तु तस्य न तु उदयति न तु अस्तमयति। अतः शब्दानां जननी त्वमत्र भुवने वाग्वादिनी इत्युच्यते। व्यापक यत् परब्रह्म नारायणमनामयं शांतता नाम यावस्था साहं शांताखिल प्रसू। अत्र शांतता नाम येषां शांत्यादि कलासु या शब्द संबंधिनी आकाश तत्व संबंधिनी एका शांति कला भवति। शांत्यातीत कला भवति तदनन्तरं शांत कला भवति। व्यापक यत् परब्रह्म नारायणमनामयं शांतता नाम यावस्था साहं शांताखिल प्रसू। अनामयस्य नारायणस्य व्यापक परब्रह्मणः या शांतता नाम अवस्था भवति। शांतता निस्तरंगता नाम यत्र सिसृक्षोन्मेषः यावत् नाभूत्। सिसृक्षोन्मेषस्य पूर्वावस्था भवति शांतता। सा शांतता नाम अवस्था अहमेव और शांताखिल प्रसू। ये शांताः अवस्था एव सर्वेषां उत्पत्ति हेतु वर्तते। यस्या मे यौदयति स्म ससृक्षा अल्प उद्यम सशब्दार्थ विभेदेन शांत उन्मेष उच्यते। इदानीं शांतावस्था एव परावस्था। यदानीं भगवती महालक्ष्मी परावस्थायां परात्मकतया परमेश्वरेण अविनाभावभूता सा भवति शांतावस्था। ततः शांत उन्मेषः उदेति। शब्दार्थयोर अविभेदाभावावस्था भवति शांतावस्था। तस्यां मे यौदेति स्म शिशिक्षास्यो अल्प उद्यमः संकल्पनाम या शिशिक्षा उदेति सा अल्प उद्यमः शब्दार्थ विभेदेन शांत उन्मेष उच्यते। तस्य शांत उन्मेष इति
नाम भवति। उन्मिषितम्, उन्मिषत्ता, उन्मिषितम्, उन्मिमीषा, उन्मिषत्ता, उन्मिमीषितम्, उन्मिषितम्। ये तंत्र सारे अस्य अवस्था अस्माभिः अधीता। तस्य शांत उन्मेष इति नाम। शब्दोदय पुरस्कार सर्वा सर्वत्र अर्थोदय स्मृता अर्धशब्द प्रवृत्त्यात्मा शब्दस्य स्थूलता ही सा। तो तत्र शब्दार्थ विभेदेन यावत् शब्दार्थयोर्विभेदः नाभूत् तावत् शांतावस्था। यावत् शब्दार्थयो ईषत् प्रस्फुटनम्, ईषत् विभेदः भवति द्विदलवत्, तदानीं तस्य शांत उन्मेष इति नाम। शब्दोदय पुरस्कार सर्वार्थोदय स्थिता स्मृता अर्थ शब्द प्रत्यात्मा शब्दस्य स्थूलता ही सा। यदानीं शब्दानाम् उदयः भवति और सर्वत्र अर्थस्य अपि उदयः भवति, अर्थात् शब्दार्थयोः पार्थक्यं यत्र भवति अर्थशब्द प्रवृत्त्यात्मा तत् शब्दस्य स्थूलता एव सा अवस्था भवति। अर्थशब्द प्रवृत्तिः किं भवति? शब्दस्य स्थूलता। बोधोन्मेष स्मृत शब्दोन्मेषोऽर्थ उच्यते। उद्यत शब्दोदय शक्ति प्रथम शांततात्मनः। सनाद इति विख्यातो वाच्यताम् असृणस्तथा नादेन सह शक्तिः सा सूक्ष्म इति परिगीयते। तो यस्य स्थूलतां शब्दस्य स्थूलतायाः स्थूलत्व दशायाः पूर्वं यः बोधस्य उन्मेषः भवति स भवति शब्दोन्मेषः, तस्य भवति नाम अर्थः। उद्यत शब्दोदय शक्ति प्रथम शांततात्मनः। शांततात्मनः यत् शब्दस्य उदयः भवति शक्तेः, शक्तिरूपस्य, तस्य नाम भवति नादः। इदानीं श्रीचक्रं यदि विपरीतक्रमेण भाव्यते तदानीम् एष एव क्रमः। नादः भवति शान्तात्मनः शब्दो शक्तेः प्रथमः शब्दोदयः यदानीम् उदीयते तस्य नाम नादः। वाच्यताम् असृणस्तदा, वाच्यताम् वाच्योऽपि मसृणः स्थितः। मसृणः, मसृणं भवति स्निग्धं। जी, मसृणं स्निग्धं सुचिक्कणं। नादात् परो यः उन्मेष द्वितीयः शक्तिसंभवः। नादात् यः द्वितीयः शक्तिसंभवः उन्मेषः भवति तस्य नाम भवति बिन्दुः। सच्चिदानंद विभवात् सकलात् परमेश्वरात् आसीत् शक्तिः ततो नादः, नादः बिंदु समुद्भवः। तो तत्र शक्तिः उदयति द्वितीयः नादः। नादात् परो य उन्मेषः द्वितीयः शक्ति। शान्तात् नादः, नादात् शक्तिः और तस्य परः बिन्दुः। द्वितीयः शक्तिः, तृतीयः बिन्दुः। सोऽत्र वाच्योऽपि मसृणस्थितः। तत्र वाच्यः अपि वाचकात् वाच्योऽपि मसृणस्थितः। एव च शब्द ब्रह्म परा वाक् नाद इति पर्यायाः। नादान्तरं य शक्त्युन्मेषः स बिन्दु पश्यन्ति इति चोच्यते। बिन्दोरनन्तरं शक्त्युन्मेष मध्यमा इति नाम। सशः उस्माण यरलव अंतस्था अचस्वराः कादयो मावसानाः अष्टवर्गाः स्वरवर्गाः पंचवर्गाः अंतस्थाः। स्पर्शाः वा भविष्यन्ति अष्टवर्गाः। पश्यन्ति नाम सा अवस्था मम दिव्या महोदया। बिंदु अवस्था एव पश्यन्ति। पश्यन्ति नाम सा अवस्था मम दिव्या महोदया। ततः परो यौन्मेषस्तृतीयः शक्तिसंभवः मध्यमा सा दशा तत्र संस्कारयति संगतिं। वाच्यवाचकभेदस्तु
तदा संस्कारतामयः। चतुर्थस्तु य उन्मेषः शक्तेर्माध्यमिकात् परः। प्रथमः शक्तेः उन्मेषा शक्ति इत्यस्मात् नादात् नाद शक्तिः नादात् शक्तिः शक्तिर्बिन्दुः न बिन्दोः बिन्दोः नादः नादात् शक्तिः और शक्तेः बिन्दुः बिन्दु एव पश्यन्ति अवस्था इति अत्र प्रतिपादितम्। सा एव पश्यन्ति दशा मध्यमा सा दशा तत्र संस्कार इति संगतिम्। ततः परो यौन्मेषस्तृतीयः शक्तिसम्भवः। तृतीयः यः शक्तिसम्भवः उन्मेषः तस्य नाम भवति मध्यमा। मध्यमायां वाच्यवाचकभेदस्तु तदा संस्कारतामयः। पश्यन्त्यां वाच्यवाचकयोर् भेदः न भवति। मयूराण्डरसन्यायेन पश्यन्त्यां और परायां शिम्बिकाकोशन्यायेन। शिम्बिकायां यथा शिम्बिकाया अभ्यन्तरे फलानि भवन्ति, शिम्बी कश्चित् संयमिति पयवाक्यं तद्वत् सम्पूर्णं सृष्टिप्रपञ्चं मध्यम तस्मिन् परायां पश्यन्त्यामपि निगृहीतं भवति। मध्यमा सा तदा दशा मध्यमा दशायां शब्दार्थयो वाच्यवाचकभेदः तत्र किञ्चित् स्फुटतरं भवति मध्यमायां। चतुर्थस्तु यौन्मेषः शक्तेर्माध्यमिकात् परः वैखरीनां सावस्था वर्णवाक्य स्फुटोदया। शक्ति ही एव नाद बिंदु और ततः पश्यन्ति मध्यमा वैखरी इति क्रमेण शक्तेरेव उन्मेषः मन्यते। वैखरी नाम सा अवस्था वर्णवाक्य स्फुटोदया। तो वर्णवाक्यादीनां तो वैखरी इति नामतः वैखर्यां वर्णवाक्य पदवाक्ययोः वाच्यवाचयोर्भेदः स्पष्टतरं भवति। अस्ति शक्तिः क्रियात्मा मे बोधरूपानुयायिनी सा प्राणयति नादादिं शक्त्युन्मेष परम्परां। शक्त्युन्मेष शान्तरूपाथ पश्यन्ति मध्यमा वैखरी तथा चतुरूपा चतुरूप वच्मि वाच्य वाच्यं स्वनिर्मितम्। तो एवं अहम स्वनिर्मितं शान्तरूपाय पश्यन्ति मध्यमा वैखरी चतुर्विधा भवति। अत्र शान्तरूपा मन्ये परा इत्यस्य टिप्पण्यां शान्तरूपाय परा इति पर्यायः दत्तम्। शान्तरूपा परा और तस्य किञ्चित् बहिर्मुखोन्मेष युक्ता शब्दार्थयोः अविनाभावभूता यत्र शब्दार्थयोः अर्थः तत्र भेदः स्पष्टं न भवति तत् पश्यन्ति। तदनन्तरं मध्यमा बुद्धिसंस्था वैखरी वाची खरत्वेन यत् सर्वेभ्यः श्रुतिगोचरा या ध्वनिर्भवति तस्य वैखरी। एवं चतुरूपा चतुरूप वच्मि वाच्य स्वनिर्मितं। स्वनिर्मितम् अर्थात मम परमेश्वर नारायण अविभिन्नया महालक्ष्म्या चतुर्विधा वाक् और चतुर्विधा तस्य वाच्यं चतुर्विधं वाचकं चतुर्विधं वाच्यं च निर्मितम्। वासुदेवाद अथ सूक्ष्मा वाच्या शान्तादयः क्रमात् अहम् एकपदी ज्ञेया प्रकाशानंद रूपी। इदानीं वैदिकः वर्तते एकः गौरीर्मिमाय सलिलानि तक्षति एकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूवुषि सहस्रापरं। तो एवं अस्य उपब्रह्मणं भवति। वासुदेवादय सूक्ष्मा वाच्या शान्तादय क्रमात् अहम् एकपदी ज्ञेया प्रकाशानंद रूपिणी। तत्र एकपदी तत्र शब्दार्थयोः ऐकलोल्यं भवति, एकभावः भवति, अतैव एकपदी। वाच्यवाचकभेदेन पुनः सा द्विपदी स्मृता। सा नाम एतावता यावत् वासुदेवादय ये शान्तादि अवस्था शान्ता और शान्त उन्मिषत् अवस्थासु अहम् एकपदी। तदनन्तरं वाच्यवाचकभेदेन सा द्विपदी स्मृता।
ये अर्थः स्पष्टं भवति। यावत् शान्त उन्मिषितं तावत्तु अहम् एकपदी ज्ञेया प्रकाशानन्दरूपिणी। तदनन्तरं सा वाक् भवति, अर्थात् किञ्चित् इदमंशस्य समायोगेन सा द्विपदी, वाच्यवाचकभेदेन पुनः सा द्विपदी स्मृता। ऊष्मान्तस्थ स्वरस्पर्श भेदाश्चाह चतुष्पदी। त्रिपदी यत्र नास्ति, अस्मिन् मन्त्रे त्रिपदी नास्ति। ऊष्मान्त स्वरस्पर्श भेदात् च सा एव द्विपदी। और ऊष्मान्त स्वर स्पर्श इति त्रिविधा भेदा। ऊष्मान्तः शशस, अंतस्थः यरलवा, स्वराः अकारादयः और स्पर्शाः कादिमान्तः। सा चतुष्पदी। तत्र त्रिपदी अपि वर्तते, किन्तु त्रिपदी सम्पत्तिः त्रिपदी न अस्मिन् मन्त्रे गायत्री गौरीमायसलिलानि तच्छत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी भूषी सहस्राक्षर परमे व्योम। ये तक्षति सलिल सर्वं द्रव्यजाति गुणाक्रिया इति अग्रिमे श्लोके अध्यस्यामः। अष्टवर्ग विभेदाच्च साहमष्टपदी स्मृता। द्विपदी वाच्यवाचक भेदेन, अष्टापदी अष्टपदी अष्टवर्ग विभेदेन। अष्टवर्ग विभेदेन अकारादि तप यश इत्यादि अष्टवर्गेण अष्टपदी। अघोष रूपेण अन्येन युक्ता नवपदी स्मृता। अघोष रूपेण ये घोष विवार संवार तत्र अघोषाः अघोषाश्च जिह्वामूल्य उपपदमानीय विसर्गः यमः। तो अघोष रूपेण अन्येन युक्ता नवपदी स्मृता। अष्टवर्गाः तदानीम् उपोपधमानीयाः किं भवति, उपधमानीयाः विसर्गाः अघोषाः यमाः। स्वरवर्गः कादिशान्तवर्गः, पंच ऊष्मवर्गः, अंतस्थवर्गः, अघोषाः। अघोषा नाम जिह्वामूलीय उपधमानीयौ विसर्गश्च। एतान् आहत्य नवरूपा नववर्गात्मिका भवति नवपदी। अहमेकपदी दिव्या शब्द ब्रह्ममयी परा घोषवर्ण स्वरूपेण वर्तेहं द्विपदी पुनः। एकपदी दिव्या शब्द ब्रह्ममयी। एकपदी तत्र भवति वेदादिवत् निरपेक्षरवः स्वयं नदति, स्वरसतोऽपि नदमाना भवति सरस्वती एकपदी। सा एव शब्द ब्रह्ममयी घोषवर्ण स्वरूपेण वर्तेहं द्विपदी पुनः पुनः द्विपदी। तक्षति सलिलं सर्वं द्रव्यजाति गुणक्रिया। तत्र सर्वं सलिलं वाक् तक्षति तक्षणं भवति, तस्मात् शब्दार्थ भेदम् उत्पादयति। सर्वं द्रव्यजाति गुणक्रिया इति द्रव्यजाति गुणक्रिया इति चतुर्था अभिदधानं माह अभिदधाना चतुष्पदी उदिता बुधैः। चतुष्पदी उदिता बुधैः। नामभावद्वयोपेता साहमष्टपदी स्मृता। अष्टपदी अविकल्प विकल्पस्था साहं नवपदी स्मृता। अत्र पुनः अस्यैव मन्त्रस्य संक्षिप्य पुनः अनुवादः क्रियते। नाम भाव भावः नाम अत्र रूप विपेक्षया। नाम भाव द्वयोपेता साहम अष्टपदी स्मृता। अविकल्प विकल्पस्था साहम नवपदी स्मृता। व्योमनि अहम परमे दिव्या ह्यनन्ताक्षरमालिनी यद वितति विस्तीर्ण पूर्णा हंता अहमालिनी। तक्षत द्विपदी त्रिपदी चतुर्पदी अष्टापदी सा नवपदी बभूवशी
नवपदी बहुक्षसी सहस्राक्षरा परमे परमे व्योमन् इत्येतत्। सहस्र शब्दः इहापि अनन्तवाच्यः अनन्तसहस्रः। अनन्तवाच्यः अनन्ताक्षरमालिनी सहस्राक्षरा सहस्राक्षरमालिनी सहस्राक्षर युता व्योमनि परमे व्योमनि परव्योमः परमाकाशः स्थूलाकाशात् अपि परतरः सूक्ष्माकाशात् परतरः और चित्ताकाशात् अपि अतीता और चिदाकाशात् अपि अतीता परमाकाशे परमे दिव्य व्योमनि अहम अनंताक्षरमालिनी नवपदी सा नवपदी सहस्राक्षरा परमे व्योमन् यद् वितति विस्तीर्णा पूर्णाहंता हमादिमा एतावता अहम आदिमा पूर्णाहंता आदिमा या पूर्णाहंता तस्य अहम आदिमा पूर्णाहंता कस्य नारायणस्य भगवतः सा पूर्णाहंता यद् वितति विस्तीर्णाः एकपदी द्विपदी त्रिपदी एकपदी द्विपदी चतुष्पदी अष्टापदी इति क्रमेण अहम विस्तीर्णः मंत्राणां जननी ज्ञेया भुक्ति मुक्ति प्रदायिनी उद्यन्ति मंत्रकल्लोला मत्त एव चिदम्बुधे। तो अहम पूर्णाहंता परात्मिका अहमेव सर्वेषां मंत्राणां जननी। कथम अनेन क्रमेण उद्यन्ति मंत्रकल्लोला मत्त एव चिदम्बुधे चिदम्बुधिः चित् सागरे मंत्ररूपी ऊर्मयः लहर्यः मत्त एव उद्यन्ति मत एव उत्पद्यन्ते ममाश्रित्य विवर्तन्ते यान्ति चास्तमुहुर्मयि ममाश्रित्य ते मंत्राः वर्तन्ते विवर्तन्ते मंत्राणां स्थितिर्भवति यान्ति चास्तमुहुर्मयि तदनन्तरं ते मयि एव लयं प्राप्नुवन्ति संविदानंद संदोह सुंदरा शब्ददेहका मंत्रा कीदृशा सन्ति संविदानंद संदोह सुंदरा संदोह इत्यस्मिन् दोह प्रपूर्णे इति धातुः वर्तते। अद्य रामसलायि जी नागता संविदानंद संदोह सुंदरा संविदानंद संदोह सुंदरा शब्ददेहगा संविदानंदस्य सुंदरम यत् संदोहः भवति दुह्यते संविच्चिदानंद रूप संविच्चित् आनंदः आनंद एव तादृश मंत्रात्मका शब्दात्मका भवति सामर्थ्यपूर्णा फलदा मंत्रात्मानो हि मन्मया वर्णापदानि वाक्यानि सह प्रकरणाः निकैः अध्यायाश्च परिच्छेदा सर्गा उच्छ्वासकास्तथा पटलाद्या अवच्छेदा प्रश्नवाकानुवाकया मंडलानि च काण्डानि संहिता विधात्मिका ऋचो यजूंषि सामानि सूकानि च खिलैः समं शास्त्र तंत्रात्मका शब्दा बाह्या बाह्यागमास्तथा भाषाश्च विविधाकारास्तास्ताः व्यक्ता व्यक्तगिरस्मृताः मंत्र रूपमिदं शक्र भावना तारतम्येन मंत्र मंत्री व्यवस्थिति। तो इदानीं मत्तः ये पूर्णाहंता स्वरूपिण्याः मत्तः मंत्राणां विस्तारः कथं भवति तत् वक्षति तद्वदति मुहुर्मयि मत्तः एव मंत्रा जायन्ते मयि एव मया मत्तः विवर्तन्ते मयि एव लयं मंत्राः पुनः कीदृशा ते मंत्रा संविदानंद संदोह सुंदरा शब्दात्मका शब्ददेहका मंत्रा सामर्थ्यपूर्ण मंत्राणाम् अचिन्त्य वीर्यत्वात् यद्वा सामर्थ्यपूर्णाः सामर्थ्यं मंत्राणां किं भवति बीजं भवति शक्तिः भवति कीलकं भवति शक्तिः भवति सामर्थ्यं यथा ओम बीजं नमः शक्तिः तद्वत् सामर्थ्यपूर्णा फलदा सर्वे मंत्रा सफला भवन्ति यदि एवं नादानुसंधान रूप केनचित् योग्येन गुरुणा मंत्र दीक्षा क्रियते शिष्यश्च मंत्र दीक्षाया अधिकारी तेन ते मंत्राः सफला भवन्ति मंत्रात्मानो हि मन्मया वर्णा पदानि वाक्यानि सह प्रकरणानि मंत्रा एव अग्रे ते मंत्रा एव
वर्ण रूपेण, पद रूपेण, वाक्य रूपेण, प्रकरण रूपेण, आहनिक रूपेण मंत्राणामेव तावत् विस्तारः भवति। अध्यायाः परिच्छेदाः तत् मंत्राणाम् अकारादि अष्टवर्ग नववर्ग इत्यादि इत्यादीनामेव मंत्रात्मकत्वम् इति मंत्राणां किं वर्तते दिव्यतरविशेषे दिवाकरजी? मंत्राणां मातृका शब्दानां देवी, मातृका देवी, शब्दानां ज्ञान रूपिणी, मंत्राणां शब्दानां मातृका देवी, शब्दानां मंत्राणां ज्ञान मातृका रूपिणी, देवी, शब्दानां ज्ञान रूपिणी, ज्ञानानां चिन्मयातीता, चिन्मयातीता, शून्यानां शून्यानां शून्य साक्षी। शून्य साक्षिणी। तो मंत्रा एव अध्याय परिच्छेद सर्ग उच्छ्वास पटल तत्र अवच्छेदः प्रश्नवाक अनुवाक मंडलानि काण्डानि संहिता यजुर्वेद पक्षे काण्डं कंडिका भवन्ति यजुर्वेदे, ऋग्वेदे मंडलानि भवन्ति, संहिता तत्र सामवेदे भवन्ति, विविधात्मिका रयो यजुंष सामानि सूक्तानि च खिलैः समं शास्त्रतंत्रात्मका शब्दा बाह्या बाह्यागमास्तथा भाषा विविधास्तास्ता व्यक्ता व्यक्तगिरस्मृतः मंत्ररूपमिदं शक्र विद्धिमतरूपवेदिनाम्। ये मम मंत्रात्मकं रूपं शब्दात् शब्द ब्रह्मात्मकं रूपं शब्दात्मकं अक्षरं रूपं जानन्ति ते तैः तत्सर्वं यत्किमपि मातृका वर्णम् अष्टवर्गं यत्किमपि वक्तव्यजातं समाश्रयति तत्सर्वं मम एव रूपं मन्त्ररूपमिदं शक्र विद्धि मधुरूपवेदिना भावना तारतम्येन मंत्र मंत्री व्यवस्थितिः। तत्र भावना तारतम्येन ये आदिमान्त्य विहीनास्तु सर्वे मंत्रा आदिमान्त्य विहीनास्ते गुरोर्लक्षणम् अयमेव आदिमान्त्यं निवेदेत आदिमान्त्य विहीनास्ते वर्णास्युः शरदभ्रवत्। अर्थात अहमन्त्रम् अहमर्थः मंत्राणां च उभयोः भावना तारतम्येन मंत्रस्य मंत्रिणश्च व्यवस्थितिर्भवति। अत्र भावना तारतम्येन यथा ओम नमो अहमर्थाय श्रीकण्ठभाष्यस्य मंगलाचरणे ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे अग्रे किमस्ति सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमो अहमर्थाय अहमर्थ एव अहमर्थे सर्वेषामेव मातृकाणाम् अकारम् आरभ्य हकारपर्यन्ते समावेशः भवति। मंत्री विभेदोऽयं भावनारूपेण किं भवति मंत्र विभेदेन भावना तारतम्येन मंत्री व्यवस्थितिः। गुप्ताशयस्तदा यश्च मंत्रज्ञः जायते भयात् मां त्रायते अयमित्यन इत्येव योगेन स्वीकृतो ध्वनिः। मननत्राणधर्मत्वात् मंत्राणां मंत्रत्वं भवति। मां त्रायते अयम् इत्येव योगेन स्वीकृतो ध्वनिः। गुप्ताशयः तदा यश्च मंत्रज्ञः त्रायते भयात्। अतएव गुप्ताशयः ये मत्री गुप्त परिभाषणार्थम अपि धातुः वर्तते। अपरा मननत्राण धर्मत्वात् तस्य यौगिकी व्युत्पत्तिः भवति। अतएव समन्त्रः सस्मृतो हन्ता विकास विकास शब्दजैः क्रमैः समुद्भूतैः शुद्धबोधान्वयो यतः सर्वे मंत्रा मदीया स्युः प्रभवा पेयवेदिनां मदीयाश्चान्यदीयाश्च भावना तारतम्यतः। सर्वे मंत्रा मदीया स्युः मंत्राणां या चैतन्यात्मिका शक्तिर्भवति तत्सर्वं केवलं शक्तिमन्त्रेषु वैष्णवमन्त्रेषु एवं भवति तन्न सर्वेषु सर्वे मंत्रा मदीया स्युः। ये एवं जानन्ति मत्तः अहमेव सर्वेषां मंत्राणां जननी मया एव मंत्राः विवर्तन्ते और मय्येव लयं मंत्राः लयं गच्छन्ति। तो एवं यह जानाति
तस्य कृते सर्वेपि मन्त्रा मदीया एव, मदीया नाम मदीया एव मम व्यक्तयः सन्ति। मदीयाश्च अन्यदीयाश्च भावना तारतम्यं। मम मन्त्रा वा सन्तु अन्येषां मन्त्रसामान्यं भावना तारतम्यतः। यतः सर्वात्मकत्वात् नेत्रतन्त्रे सर्वात्मकत्वात् भगवतः नेत्रजितमन्त्रस्य सर्वेषामेव मन्त्राणां किमस्ति वाचकत्वं। सर्वेषु एव मन्त्रेषु तस्य व्याप्तिः मन्यते। मंत्रात्मकः भगवान् नेत्रजित् यथा सर्वत्र व्याप्तः अन्यमन्त्रेषु अपि व्याप्तः, तद्वत् इहापि भावभावात्मकं ब्रह्म स्वारस्येन विशन्ति ते। एवं ये जानन्ति प्रकृत्यन्वयिनो ये मन्त्रा मदीयास्यु प्रधानतः ते सर्वे मम भवद्भावात्मका मन्त्रा स्वारस्येन भवद्भावात्मकं ब्रह्म स्वारस्येन विशन्ति ये विशन्ति। प्रकृत्यन्वयिनो मन्त्रास्तारिकादयः मन्त्रादो यान्ति ते भाव भवदुत्तरम्। ते उत्तरं भवदुत्तरं भावं भवोत्तीर्णं भावं ते स्वरसतोऽपि यान्ति। अर्थात् केनापि प्रयोगम् अन्तरेण तत्र किमपि प्रयोगादिकं यद्वा भावना क्रियायाः कर्तृत्वं तत्र नास्ति। ये प्रकृति अन्वयिनो ये मन्त्राः सन्ति, अत्र तारकमन्त्रः उत्तारकमन्त्रः द्विविधः भवति। तारिकादयः ये सर्वेपि स्वरसतोऽपि ये भवदुत्तरं भावं यान्ति। ते अपवर्गप्रदा ज्ञेया सर्वेपि मे अपवर्गप्रदा ज्ञेया। तारप्रासादादयः तारमन्त्रः प्रासादमन्त्रः प्रासादमन्त्रः परात्रिशिकायाम् अस्माभिः अधीतम्। अत्र केचन प्रासाद इत्यत्र हकार पूर्वं प्रासादम् इच्छन्ति। प्रासाद परा प्रासाद इति भेदेन द्विविधः भवति प्रासादः। भावोत्तरा समावापि ये भजन्ति भवत्स्थितिं भोगापवर्गदा मन्त्रा ज्ञेयास्ते तारिकादयः। तारमन्त्रः प्रासादमन्त्रः अपवर्गप्रदा भवन्ति। एकान्ततः मोक्षुणां कृते मोक्षः निर्वाण वा भवती दीक्षा निर्वाणगामिनी परात्रिशिकायाम् उक्तम्। तारकमन्त्रेण और प्रासादमन्त्रेण अपवर्गस्य प्राप्तिर्भवति और तारिका उपतारिकाभिः भवति भोगश्च अपवर्गश्च। विशन्ति भावमेवैके यान्त्येके भवदेव च भुक्तिदा मुक्तिदाश्चैव द्वितयेते व्यवस्थया प्रकृत्यन्वयिनामेव स्वभावपरिकीर्तिता द्वितयेते वितन्वते। भुक्तिदा मुक्तिदाश्चैव द्वितयेते द्वितये तारिकादय उपतारकादिमन्त्रेषु एवं व्यवस्था भवति। प्रकृत्यान्वयिनामेव स्वभावपरिकीर्तितः। ये प्रकृत्यन्वयना प्रकृतेः अन्विताः ये मन्त्राः सन्ति स्वभावः अभिसन्धिबलात् सर्वं द्वितयेते वितन्वते। इत्युक्तेन त्रिगुणपरिणामत्वात् शब्दस्य विवर्तन्ते विवर्तन्ते अत्र परिणाम इति अर्थे विवर्तः भवति तत्त्वतो अन्यथा परिणामः। तत्त्वतो अन्यथा अतत्त्वतो अन्यथा परिणामः भवति विकल्प विवर्तः। अतत्त्वतो अन्यथा परिणामः तत्र विवर्तन्ते मत्तः मन्त्रा विवर्तन्ते। अस्य क्रमः कश्चित् अलङ्कारशास्त्रं भवति। अलङ्कार केनचित् तस्य मङ्गलाचरणे पश्यन्ति मध्यमा वैखरी परायाः विवर्ता तत्र मङ्गलाचरणश्लोके लिखितम्। परावाक् एव पश्यन्ति मध्यमा वैखरी इति रूपेण विवर्तते। तत्र विवर्तः भवति अतत्त्वतो अन्यथा परिणामः। तो वस्तुतः परायां विकृतिः नास्ति। परा तु परमेश्वरेण सदैव अविनाभावभूता। तत् किञ्चित् आश्यानतां प्राप्ता शब्दार्थयोः ईषट् प्रस्फुलन द्विदलन प्रविकसन इत्यादि अवस्थासु आपन्ना एव परा
एवं रूपेण परा एव वैखर्यादि रूपेण निर्दिश्यते। शिक्षा लक्षणा पूर्वा पूर्णाहंता हरेरहं सृष्टा रूपा पराशक्ति रूपा इत्येव उदितास्म्यहम्। ओम पद्मानने पद्मिनि पद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधत्स्व। ओम विश्वं दर्पण दृश्यमान नगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसूर्यै स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। दक्षिणामूर्तये तुभ्यं बटमूलनिवासिने ध्यानयुगनिरताङ्गाय नमः रुद्राय शम्भवे। नमः रुद्राय शम्भवे। अच्छा, ओम नमो अहमर्थाय लोकानां सिद्धि हेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। तो विद्यां च सद्वेदो वयं सह एवेत्रिभिः मंत्रेभ्यः समुच्चय क्रमनियमः समर्थितम्। अत्र द्विता अभिहितस्य अन्यथा तत्र अधीतम् अध्ययनविधिः अस्य प्रायश्चित्तं यद् भवति वेदस्वरूपे किं द्विविधं तस्य द्विविधस्य प्रायश्चित्तस्य प्रसङ्गः आसीत्। प्रत्यवाय प्रसङ्गः एकस्तु विधियतिक्रमेण तदज्ञाने अध्ययनादिषु अप्रवृत्त्या च प्रत्यवाय प्रसङ्गो द्रष्टव्यः। उभयथापि अवर्जनीयः तदज्ञाने। अत्र स्मृत्यादिभिः लब्धपरमात्मलक्षणानाम् अपि यः पुरा स्मृत्यादिभिः परमात्मनः यानि लक्षणानि दत्तानि तानि एव स्वात्मभेदेन अभ्युपगम्य तत्र ब्रह्मविचारः भवति। ब्रह्मविचारो हि नाम स्वात्मभेदेन अभ्युपगतिः। यतो हि भूतं ब्रह्म सर्वात्मभूतः ब्रह्म तस्य विचारः तत्र पुरुषव्यापारतन्त्राभावः तस्य विचारः इत्येव तस्य स्वात्मभेदेन अभ्युपगतिरेव तत्र विचारः। अत्र यः आराध्यः इति लिखम् आराध्याराधक तारतम्यं यत्र प्रोक्तं धर्मकर्म जिज्ञासा विचारद्वयोर्यत् आराध्याराधकभावः यत् प्रोक्तं पुराध्यायेषु अध्यायेषु तत्र आराध्यः अत्र मन्ये उपास्य ब्रह्मविषये न तु जिज्ञास्य ब्रह्मविषये। जिज्ञास्य ब्रह्मणः भूतं हि ब्रह्म पुरुषव्यापारतन्त्रा अभावः। तत्र तस्य ब्रह्मजिज्ञासायां यत् पूर्वमेव ब्रह्म वर्तते स्वभावभूतं तस्य जिज्ञासा कर्मजिज्ञासा कर्मविचार इत्यस्मात् भिन्नं भवति। तो यदि विधियतिक्रमेण तदज्ञानेन अध्ययनादिषु अप्रवृत्त्या च प्रत्यवाय प्रसङ्गो द्रष्टव्यः। अत एव स्वाध्यायानन्तर्यम् स्वाध्यायो ध्येतव्यः। अत्र यत् तव्य इत्यस्य विधिषध्ययनविधेनन्यो न दृश्यता। अध्ययनं किं गुरुमुखोच्चारण अनुच्चारण रूपम् अध्ययनं इत्यकामेनापि स्वीकर्तव्यम्। एतावता अक्षरग्रहणं यावत्तु अर्थज्ञानस्य यस्य रसिकत्वं नास्ति रस्यत्वं नास्ति अर्थज्ञाने अधीयताः माणवकस्य यदि अर्थज्ञाने भी रुचिः भवति तर्हि शोभनं। यद्यपि रुचिः नास्ति
तर्हि अपि कामेनापि स्वीकर्तव्यम्। अध्ययनम् अक्षरग्रहणं तु यावत् सामान्यम्। एवञ्च दृष्टफलेषु अर्थावबोधे विधिरन्यतो सिद्ध्यः तात्पर्यस्य सिद्ध्यर्थो न तु स्वाध्यायात् अध्ययनजन्यार्थज्ञानवत् एव तत्तद्वाक्योक्तम् उक्तं फलं भवति इति नियमार्थो नाभ्युपायान्तरे अर्थज्ञाने प्रत्यवायदर्शनार्थ इति निषेधवाक्यात् न प्रागुक्तो दोषिदिवादि ह्यः अधीतमस्माभिः अतो अध्ययनविधिः क्रमविशेषविशिष्टतया एव स्वाध्यायाध्ययनं विधत्ते। स्पष्टम्? उच्चैष्ट्वम् अत्र नियमः कश्चित् ह्यः अद्य न आगतः। ऋगादीनाम् उच्चैः ऋग्वेदः उपांशुना यजुर्वेदः सामवेदः इति उच्चैष्ट्वादिस्वरविधिषु वेदोपक्रमणे ऋगादिपदानां ऋग्वेदादिषु लक्षणा इत्यादि यत्र तु नैतादृशं फलम् अस्ति तत्र क्रमस्य जपयज्ञादिमात्रोपयोग इति। न च एवम् अध्ययनस्य अर्थज्ञानादिफलान्वये तव्यप्रत्ययोक्तस्वाध्याय प्राधान्यभङ्गो दोषः। तत्र तव्यप्रत्यये यत् स्वाध्यायप्राधान्यं यत् आगच्छति स्वाध्यायो ध्येतव्यः इत्यस्मिन् तु तव्यप्रत्ययेन यत् तत्र प्राधान्यं यत् निश्चीयते तस्य भङ्गरूपदोषः तत्र न आयाति। स्वाध्यायस्य उपादेय अध्ययन गुणत्वेपि तस्यार्थ सिद्धम अध्ययन संस्कार्यत्वम् अपि अस्ति। अध्ययनस्य तत्संस्कृत स्वाध्यायं द्वारम् अनपेक्ष्य तदर्थज्ञानादि निष्पादकत्वा संभवात्। श्रुताध्ययनादिभिः संस्कृतस्य एव श्रुताध्ययनादि द्वारा स्वाध्यायादिभिः संस्कृतः तद्व्यतिरिक्तम् अर्थज्ञानादि निष्पादकत्वा संभवात्। अर्थज्ञानम् और तदनन्तरं भवति तात्पर्यज्ञानं यद्वा ब्रह्मविचारः तन्न संभवति। तव्यप्रत्ययेन चरुपदधाति इत्यत्र द्वितीयया चरोरुपधानसंस्कार्यत्वेन उपधानसंस्कार्यस्य एव तस्यानुवाद इत्युपपत्तेः प्रकरणातेन चरुम् उपदधाति इति विधिना चरूपदाने स्थलाङ्गं यस्मिन् स्थले चरुः स्थाप्यते स्थलाङ्गतया न एवम् यः अस्माभिः यस्य विचारः कृतः एवं स्वाध्यायस्य उपादेयत्वे सति एव स्वाध्यायो धितव्य इति स्वशाखामात्राध्ययनविधिः इति सिद्धान्तमर्यादा संगच्छते। तो स्वाध्यायो स्वाध्याय इति पदेन नैरुक्तिकाः यद्वा वैदिकाः स्ववेदाशाखाध्ययनं एव इच्छन्ति। अत्र केषाञ्चित् वैकल्पे अतीव दुर्बलपक्षे स्वाध्याय पातञ्जलदर्शनोक्तं स्वाध्यायः प्रणवादीनां पवित्राणां मन्त्राणां स्वाध्यायः गायत्र्यादीन् मन्त्राणां वा तस्यापि स्वाध्याय इति पदेन संगतिः भवति, किन्तु तत्तु अवैदिकपक्षे स्व इति पदेन स्ववेदशाखायाः पिता प्रमिता और परंपरया तो अत्र स्वाध्याय इति पदेन पितृपरम्परातः यः स्वाध्याय आगच्छति तस्य प्रसङ्गः परम्पराया नहीं पितृपरम्पराया ये अमुको शाखीयोऽयम् अहम स्वपुत्रं भवते मम इत्थं भूतस्य मम पुत्रं भवान् अध्यापयतु इति कृत्वा आचार्यसमीपं यत् नयनं भवति तस्यैव उपनयनस्य मुख्य श्रीचरणाः इति वयं नमस्कारं कुर्मः तर्हि तत्र गोत्रादि संकीर्त्य तद् यजुशाखाध्यायी इत्यादि अपि
कथयिष्यामः वा? सर्वे अप्य अमुको हम अमुक शाखा अमुक नाम ब्राह्मण अमुक अमुक प्रवरान्विताः प्रवरान्विताः अमुक वेद शाखा अमुक सूत्रः अमुक महान सामवेदीयः। न हम तो यजुर्वेदीयः। तो अमुक शाखीयः अमुक सूत्र श्रौत सूत्र और किं भवति श्रौत सूत्र सूत्रम और अमुक गृह्य सूत्रम अमुक शिखा सूत्र अमुक शिखा अमुक पादादि तत्र ब्रह्म अत्र उत्तरभारते उत्तराखण्डे ब्रह्मलिङ्ग इति अस्य अभिधानं भवति। यैः लिङ्गैः ब्राह्मण निश्चीयते तस्य ब्रह्मलिङ्ग। दक्षिणे तनया इति पदवाच्यं भवति। भवत्प्रान्तीयेषु तनया इति कथयन्ति सर्वजनाः। तस्य तनया किं भवति। तो एवं तत् पितृपरम्परातः अस्मिन् श्रीकण्ठाचार्यमते शिवार्गमणिदीपिकाकारमते अपि पितृपरम्परातः स्वाध्यायः अर्थात् स्ववेदशाखायाः किं भवति स्ववेदशाखायाः अध्ययनं भवति स्वाध्यायः। आचार्यपरम्परता नहीं। अतैव आचार्याः यत्तु स्वशाखीया एव आचार्याः भवन्तु नो चेत् चतुर्षु वेदेषु निष्णाताः सर्वासु शाखासु निष्णाताः आचार्याः वा भवन्तु। एवं स्वाध्यायो ध्येतव्यः इति स्वशाखामात्राध्ययनविधिरिति सिद्धान्तमर्यादा संगच्छति। अध्याय शब्दोक्तायां शाखायाम् एकवचनोक्तस्य एकत्वस्य शब्दोक्तस्य पितृपितायः अधीतम् अस्माभिः। पितृपितामहादि परम्परागतत्वरूपस्य आत्मीयत्वस्य वा विवक्षितं शक्यते। तत्र वा इति पदेन केचित् भिन्नशाखीयेषु उपनीतः आचार्य परंपरातः अपि तस्य अध्ययनविधिः चलति, किन्तु तत्र वैकल्पिकम् नहीं। पितृपरंपरातः वेदशाखादिनिश्चयः वैकल्पिकः वा विवक्षितुं शक्यत्वात्। स्वाध्यायस्य उद्देश्यत्वे तु तद्विशेषणविवक्षाया असम्भवात् सा न संगच्छति। अत्र आचार्य परंपरा वा पितृपरंपरा वा इति तत्र वैकल्पिकम्। अस्मात् तात्पर्यसिद्ध्यर्थम् अर्थज्ञानमपि संभवस्थलेषु अध्ययनविधिफलत्वेन अभ्युपगन्तव्यम् इति चेत् मयि तात्पर्यसिद्ध्यर्थम् अर्थज्ञानमपि संभवस्थलेषु अध्ययनविधिफलत्वेन अभ्युपगन्तव्यम् इति चेत् मयि यावान् अर्थोदपाने सर्वतः सम्प्लुतोदके किं वर्तते तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानताम्। आत्मज्ञः ब्राह्मणः ब्राह्मणस्य सर्वेषु वेदेषु मन्त्रब्राह्मणयोर्वेदनाम तत्र वेदराशि इत्यस्य अक्षरप्रतिग्रहण अर्थज्ञान इत्यस्मिन् तस्य नास्ति प्रवृत्तिः। यावान् अर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु कश्चित् तृषार्तः विस्तीर्णां जलराशि पूर्णं सरोवरं सम्प्राप्य यावत् चुलुकापरिमितम् एव जलं पास्यति सुपात्रपरिमितं वा आहरिष्यति सम्पूर्णं जलं तु नैव आनीयते केनापि। तद्वत् इहापि सम्पूर्णम् अनन्तो वै वेदाः क्वचिदस्याः परमं जगाम। तत्र सम्पूर्णं वेदराशिः न तु कश्चित् न तो अध्यापयितुं शक्नोति। सम्पूर्णं वेदराशिम् अधीत्य तदनन्तरम् अर्थज्ञानं स्यात्। अर्थज्ञानानन्तरं तात्पर्यनिश्चयः स्यात्। तात्पर्यनिश्चयानन्तरं ब्रह्मविचारे प्रवृत्तिः स्यात् इति व्यावहारिकम्। तत्र आख्यानं वर्तते बृहस्पतिरिन्द्राय तत्तु प्रतिपदरीत्या व्याकरणज्ञानं दत्तवान्। प्रसंगे बृहस्पतिः इन्द्राय शब्दशास्त्रं प्रतिपदरीत्या अध्यापयति स्म। तस्य पारं न जगाम।
क्वचित् आरण्यकेषु ब्राह्मणेषु कथा वर्तते अस्य हम्म। भरद्वाजः इन्द्रः भरद्वाजाय भरद्वाज महर्षि भरद्वाजाय अध्यापितवान् न पृष्टवान् भरत आयुषः अर्धं भवते दास्यामि तर्हि भवान् किं करिष्यति स कथयति अहम् अध्येष्यामि बहु अध्ययनम् अवशिष्टं भरद्वाजः कथयति पुनः कतिचित् दिव्यवर्षाणाम् अनन्तरं सः अर्धं दत्तवान् पुनः यदि स्वायुष अर्धं दास्यामि किं करिष्यति स कथयति अहं पुनः अध्ययनं करिष्यामि अस्य वैदिकपक्षेपि शब्दराशेः परम्परां कोऽपि प्राप्तुं न शक्नोति लोकव्युत्पत्तिसिद्धस्य शब्दानाम् अर्थपरत्वस्य अर्थपरत्व स्वौत्सर्गित्वस्य क्वचित् अलौकिकवाक्ये वक्तृदोषाद् अपवादेऽपि अपौरुषेये वेदे तदभावात् निरपवादस्य स्वतः एव तस्य अर्थज्ञानोद्देशक शब्दोच्चारण विधि निरपेक्षतया तत्सिद्ध्यर्थं तव्यप्रत्ययोपात्तत्वेन श्रुतम् अक्षरावाप्ति फलम् उल्लङ्घ्य तत्फलभूतस्य अर्थज्ञानस्यापि वैधफलकत्वकल्पना योगात् तो तत्फलभूतस्य अर्थज्ञानस्यापि वैधफलकत्वं वैधफलक यत् विहितं तस्य विधेर्यत् फलं तत् वैधफलत्वं तस्य वैधफलत्वस्य कल्पनायाः अस्मिन् प्रकृतिके अध्ययने तस्य तद् न संगच्छति स्पष्टं भवति न वा श्रवण अक्षराव्याप्तिफलम् उल्लङ्घ्य देवतादिषु जन्मना प्रतिभातः भवति वेदार्थः तस्य कृते गुरुकुलवास ब्रह्मचर्य उपनयन गुरुकुलवासादि परम्परायाः आवश्यकता न भवति तद्वत् विशुद्धसत्त्वप्रधानत्वात् तद्वत् इहापि स्यात् चेत् तो तत्र स्वाध्यायतव्यप्रत्ययेन स्वाध्यायो ध्येतव्यः स्वाध्यायो हि नाम अक्षरग्रहणं तदनन्तरम् अक्षरग्रहणस्य अर्थज्ञानं फलम् अर्थज्ञानस्य ब्रह्मविचारः फलम् अस्य कल्पनायाः यदि एनं क्रमम् अक्षरावाप्तिफलम् उल्लङ्घ्य अक्षर तो इत्यपि तर्केण अपि न सिद्ध्यति यदि अक्षरावाप्तिर्न भवति अर्थज्ञानं कस्य भविष्यति अग्निमीडे इत्यादिषु अकार अग्निमीडे इत्यादि अकार गकार नकार मकार ईकार इत्यादि अक्षराणां ग्रहणं यदि न भवति विधिपूर्वकं तो अग्नि इत्यादि पदानाम् अर्थज्ञानं न भविष्यति तो एवं यदि कदाचित् स्यादपि अक्षरग्रहणं विना एव अर्थज्ञानं स्यात् तो तत्र तस्य किं न भवति अर्थज्ञानस्य वैधफलकत्वकल्पना योगात् तस्य विहितम् अध्ययनं न भविष्यति तस्य नाम अत्र वादी आशंकते ननु शब्दानाम् अर्थपरत्वमात्रं व्युत्पत्तिसिद्धं न तु अग्निहोत्रादिवाक्यं विशेषपरम् इत्यपि यत्तत्तु तत्तदर्थविशेषबोधमुद्दिश्य उच्चारणम् अपेक्षते इति तदर्थम् अर्थज्ञानस्य वैधाध्ययनफलत्वं कल्पनीयम् इति चेत् न अर्थज्ञानस्य वैधाध्ययनफलत्वं कल्पनीयम् इति चेत् न अध्ययनविधिनापि तदलाभात् अध्ययनविधिनापि अर्थज्ञानस्य मुख्यत्वं न भवति न हि अध्ययनविधेः प्रतिवाक्यं तत्तदर्थज्ञानम् उद्दिश्य वाक्यस्य उच्चारणविधाने व्याप्रियते अध्ययनविधिः अत्र भवति प्रतिशाखायां वेदेषु अध्ययनविधिः भवति कथम् अध्येतव्यं तस्य विधिः भवति न प्रावृतशिरः न शिरः कम्पयन् न प्रौष्ठपादः इत्यादिवत् अध्ययनविधिः अनाध्यायाध्ययन इत्यादीन् व्यावृत्य शूद्रस्य शृण्वतः तच्चाध्ययनविधिः इत्यस्मिन् अन्तर्भूतं प्रतिवाक्यं तत्तदर्थज्ञानम् उद्दिश्य तत्तद् वाक्योच्चारणविधाने व्याप्रियते अध्ययनविधिः तत्र न व्याप्रियते स्वाध्यायाध्ययनेन यद् भावयितुं शक्यं तद् भावयेत् इति विधाने
सति अग्निहोत्रादिवाक्याध्ययनेन न्यायलभ्य तत्तदर्थविशेषज्ञानम् एव भावयितुं शक्यम् इति तत्रार्थविशेषतात्पर्यम् अर्थतः सिद्ध्येत् इति चेत् तर्हि अग्निहोत्रादिवाक्यानाम् औत्सर्गिकम् अर्थपरत्वम् एव न्यायपर्यालोचनया तत्तदर्थविशेषतात्पर्यरूपतया पर्यवस्यति इति एव अस्तु किमर्थावबोधम् उद्दिश्य उच्चारणविधिना अध्ययनेन स्वाध्यायाध्ययनेन यद् भावितुं शक्यं तद् भावयेदिति विधाने सति अध्ययनेन न्यायलभ्यः तत्तदर्थविशेषज्ञानम् एव भवितुं शक्यं तत्र अर्धविशेषतात्पर्यम् अर्थतः सिद्ध्येत् अर्थात् अध्ययनम् अक्षरग्रहणं विनापि सिद्ध्येत् तर्हि एकः अत्र अस्य उदाहरणं वर्तते केचन कुष्कण्डिकां जानन्ति कुष्कण्डिका भवति अग्नेः पञ्चभूतसंस्काराः परिसमोहनं प्रस्तरणं तत् आदिभिः तत् केचन कुर्वाणाः तत्र अक्षरशः यत् लिखितं कुष्कण्डिकाविधानं तम् उच्चारयन्नेव कुर्वन्ति एकः जानाति किन्तु तस्य अनुवाक् इति नामधेय तेन न ज्ञातं तत् श्रुकुमूलेन त्रिः तत्र उल्लिख्य किञ्चित् क्रव्यादंशं निक्षिप्य नैऋत्यकोणे ईशानकोणे वा निक्षिपेत् इति लिखितं जानाति और जानन् तत् कथं क्रियते इति कर्म अक्षरज्ञानं विनापि तस्य कर्मज्ञानं भवति तद्वदत्र नास्ति अत्र अध्ययनविधिः स्वाध्यायाध्ययनेन यद् भावयितुं शक्यं तद् भावयेदिति विधाने सति अग्निहोत्रादिवाक्याध्ययनेन न्यायलभ्यः तत्तदर्थविशेषज्ञानम् एव भावयितुं शक्यम् इति तत्र अर्थविशेषतात्पर्यम् अर्थतः सिद्ध्येत् अर्थतः तत्र तत्तात्पर्यम् अर्थतः सिद्ध्यति एव इति चेत् तर्हि अग्निहोत्रादिवाक्यानाम् औत्सर्गिकम् अर्थपरत्वम् एव न्यायपर्यालोचनया तत्तदर्थविशेषतात्पर्यरूपतया पर्यवस्यति इति एव अस्तु किमर्थावबोधम् उद्दिश्य उच्चारणविधिना स्पष्टं जातम् औत्सर्गिकम् अर्थपरत्वम् एव न्यायपर्यालोचनया तत्तदर्थविशेषतात्पर्यरूपतया पर्यवस्यति तो अर्थावबोधम् उद्दिश्य उच्चारण विधिना किम् यदि च लोके दृष्टम् इत्येतावता वेदे अपि अर्थावबोधम् उद्दिश्य उच्चारणम् आद्रियेत तदा स्वतंत्र वक्तृ विवक्षित इतरार्थावबोधम् उद्दिश्य श्रोतृभिरुच्चारणे कृते तस्य वाक्यस्य तत्तात्पर्यं न दृष्टम् लोकेपि दृष्टम् एतावता वेदे अपि अर्थावबोधम् उद्दिश्य उच्चारणम् आद्रियेत यदि च लोके दृष्टम् एतावता लोके लोकरूढ्या यद्भवति तद्वेदे न भवति वा न भवति लोके एवं दृश्यते एवं प्रसिद्धम् इति पक्षम् इति कृत्वा वेदेपि अर्थावबोधम् उद्दिश्य उच्चारणम् आद्रियेत तदा स्वतंत्र विवक्षित इतरार्थावबोधम् उद्दिश्य श्रोतृभिः उच्चारणे कृतेपि तस्य वाक्यस्य तत्र तात्पर्यं न दृष्टम् यदि केवलम् अर्थावबोधम् उद्दिश्य यदि श्रोतृभिः उच्चारणं कृतेपि तस्य वाक्यस्य तत्र तात्पर्यं न दृष्टम् किन्तु स्वतंत्र वक्त्रा यस्यार्थस्यावबोधम् उद्दिश्य उच्चारणं कृतं तत्रैव तात्पर्यं दृष्टम् वाजिः यूपः तत्र आदित्यो यूपः विष्णोः रराटं विष्णुः रराटी तो इत्यादिषु धूरसि यम अर्थम् अवबोध्य यस्य अर्थस्य अवबोधम् उद्दिश्य उच्चारणं कृतं तत्रैव तात्पर्यं दृष्टम् स्वतंत्र वक्त्रा किन्तु स्वतंत्र वक्तृ विवेक्षित इतरार्थबोधम् उद्दिश्य श्रोतृभिः उच्चारणे कृते अपि तस्य वाक्यस्य तत्र तात्पर्यं
न भवति, न दृष्टं, लोकेऽपि न दृष्टं, वेदेऽपि न दृष्टं। तत्रैव तात्पर्यं दृष्टम् इति वेदस्य तात्पर्यसिद्ध्यर्थं पौरुषेयत्वम् अपि कल्प्यते। तो अर्थात किंतु स्वतंत्रवक्ता स्वतंत्र यः वक्तुं स्वतंत्रः कर्ता वचनमपि कर्मैव यस्य अर्थस्य अवबोधम् उद्दिश्य उच्चारणं कृतं तत्रैव तात्पर्यं दृष्टम् इति वेदस्य तात्पर्यसिद्ध्यर्थं पौरुषेयत्वम् अपि न कल्प्यते। तो वेदस्य पौरुषेयत्वे बाधा आयाति। यदि कमपि अर्थविशेषम् उद्दिश्य उच्चारणं क्रियते, यः गकारः पुरा हिरण्यगर्भेण ब्रह्मणा यः गकारः उच्चारितः अक्षरः स एव इदानीं ये वेदाभ्यासिभिः माणवकेभ्यः स एव गकारः उच्चार्यते। इतरेभ्यः शब्देभ्यः वैदिकानां वर्णानाम् उच्चारणे यदेव वैशिष्ट्यं यत् गकारस्य लोपः न भवति। वेदे लोकव्यवहारे यः गकारः इदानीं मया उच्चारितः स गकारः गकाराग्रे ककार रकार इत्युच्चारण समकालिकम् एव नष्टम्। गणानां द्वे इत्यस्मिन् यः गकारः णा इत्यस्य पूर्ववर्ती गकारः यत् हिरण्यगर्भेण ब्रह्मणा पुरा उच्चारितं स एव गकारः इदानीम् अद्यावधिकः उच्चार्यते। तस्य नित्यत्वात् वैदिकस्य शब्दस्य स एव गकारः भवति। तर्हि एव वेदाध्ययने यत् बहु आडम्बरः भवति। स एव गकारः इदानीम् उच्चारणीयः। अनाध्यायाध्ययनं निवार्य एवं विधिना विधिपूर्वकं वेदाध्ययनं भवति। विधिपूर्वकं वेदाध्ययनम् अत्यन्तम् आवश्यकं वर्तते। किन्तु तत्रापि एकला न दीयते। क्वचित् एकलाः वेदाभ्यासं समये वेदाध्ययनं सर्वेपि वेदाध्ययने ये कृतं वेदाध्ययने अग्रे वक्ष्यति। वस्तुतस्तु वेदानां यदि एवं स्यात् स्वतन्त्रवक्ता यस्य अर्थम् उद्दिश्य यदुच्चारितं तत्रैव तस्य तात्पर्यं। तो प्रतिवक्ता प्रति उच्चारणे तात्पर्यं भिन्नं भिन्नं स्यात्। गौ इति किं भवति यास्के गो गमा जमा क्षमा इति कति पर्यायाः सन्ति? 13 परिमिता पर्यायाः सन्ति पृथिवी इत्यस्य। गो इति पदस्य लोके वर्तते गोबलिवर्धन्याय। स्वतंत्रेण यस्यार्थम् अवबोधम् उद्दिश्य यदुच्चारितं तदेव तस्य तात्पर्यं। यदि वेदेपि एवं स्यात् तर्हि वेदे अपौरुषेयत्वं प्रसज्येत। यम् अर्थमुद्दिश्य ब्रह्मणा यस्य पदस्य यमर्थम् उद्दिश्य उच्चारणं कृतं तमेव अर्थं पुरस्कृत्य इदानीमपि वेदाध्यायिभिः तस्य पदस्य उच्चारणं क्रियते। अत्र अग्निशब्दः वर्तते। लक्षणम् इति घनान्तात् परः वर्तते। अग्रे वक्ष्यति। तो अत्र अनया रीत्या वेदे पौरुषेयत्वमपि कल्प्यते। अपौरुषेयत्वं वेदानां नावशिष्यति। वस्तुतस्तु लोकेऽपि नोच्चारणाधीनं तात्पर्यं। लोकेऽपि उच्चारणाधीनं तात्पर्यं न भवति। कथम् एकाकिना मौनिना लिखित्वा दत्ते परेणापि एकेनैव लिखितं दृष्ट्वा मनसा अनुसंहिते श्लोकादौ उच्चारणाभावात्। तो एकेन कश्चित् मौनव्रती महात्मा स्यात् तेन मौने किञ्चित् लिखित्वा कस्मैचित् दत्तं। परेणापि एकेनैव लिखितं दृष्ट्वा लेखकेन यद् लिखित्वा दत्तं दृष्ट्वा मनसा अनुसंहिते श्लोकादौ उच्चारणाभावात्।
तत्र उच्चार अक्षरग्रहणं विनापि अर्थज्ञानं भवति भवति न वा? भवति। भवति। किं तु अस्मद्वाक्यात् एतदर्थप्रतीतिर्भवतु इति विवक्तृविवक्षाधीनं तत्। मम वाक्यात् एवं एवं अर्थप्रधान तत् एतद् अर्थप्रतीतिर्भवतु इति वक्तृविवक्षाधीनं तत्। अतः तात्पर्यसिद्ध्यर्थम् अध्ययनविधेर् अर्थावबोधकफलकत्वकल्पनायाः कथञ्चिदपि नावकाशः। किं तावत् प्राप्तम्? अक्षरग्रहणम् अत्र तव्य इति प्रत्ययेन स्वाध्यायो ध्येतव्य इत्यस्मिन् तव्यप्रत्ययेन अक्षरग्रहणं तदनन्तरं तस्य फलम् अध्ययनविधेर्फलम् अक्षरग्रहणम् अक्षरग्रहणस्य फलम् अर्थज्ञानम् अर्थज्ञानस्य फलं भवति पूजितविचारः मीमांसा ब्रह्मविचारः वा स्यात् धर्मविचारः वा स्यात्। वक्तृविवक्षा तु अपौरुषेये वेदे न संभवति इति व्युत्पत्तिसिद्धम् अर्थपरत्वं लोके वक्तृविवक्षिते विशेषे पर्यवस्यति। वक्तृविवक्षा अपौरुषेये वेदे न संभवति। वक्तृविवक्षा वक्ता किमर्थं मनसि निधाय वदति तत् अपौरुषेये वेदे न संभवति। निरपेक्षरवः श्रुतिः और तत्र श्रुतीनामपि किम् औत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः किं कस्मिन् वर्तते? मीमांसाशास्त्रे वर्तते। नैसर्गिकः वैदिकेषु पदेषु शब्दार्थयोः सम्बन्धः नित्यम्। तत्रापि वक्तुः कश्चित् अवरस्य वक्तुः पाठकः यमुद्दिश्य पठति वेदान् पठति तत्पौरुषेये वेदे तन्न संभवति। तेन वेदानाम् अपौरुषेयत्वं वा न भविष्यति। पौरुषेयत्वं वेदानां पौरुषेयत्वं वा प्रसक्ष्यति यद्वा वेदेपि अर्थान्तरूह इत्यादि कश्चित् दोषः भविष्यति। लोके वक्तृविवक्षिते विशेषे पर्यवस्यति। वक्तृविवक्षा तु अपौरुषेये वेदे नैव संभवति। वेदे न्यायलभ्ये विशेषे तदनुसारेण लक्षणादिकल्पनाम् इत्येव अभ्युपगन्तुं युक्तम्। वेदे न्यायलभ्ये विशेषे तदनुसारेण लक्षणादिकल्पनम् इत्येव अभ्युपगन्तुं युक्तम्। अतएव वाक्यानां तात्पर्यसिद्धम् एव अध्ययनविधेर् व्यवधारकत्वेन व्यवधारणकल्पक न्यायं मन्वानेन भवदेवेनापि चके। अतएव वाक्यानां तात्पर्यसिद्धिमेव अध्ययनविधेर् व्यवधारणकल्पकन्यायं मन्वानेन भवदेवेनापि। भवदेवः कश्चित् अस्य भविष्यति विद्वान् अस्य आचार्यः स्वाभिमतन्यायबलेनैव स्वाध्यायावाप्तिमात्रस्य फलता प्रत्यायकं तव्यप्रत्ययस्वारस्यम् उल्लङ्घ्य स्वाध्यायाध्ययनेन अर्थावबोधं भावयेदिति व्यवधारणकल्पनाङ्गीकृता। भवदेव नाम कश्चित् विद्वान् आसीत्। तेन स्वाध्यायाध्ययनेन अर्थावबोधं भावयेदिति व्यवधारणकल्पना अङ्गीकृता। न हि अध्ययनविधेरुक्ततात्पर्यार्थतात्पर्यनिश्चयो अयमर्थावबोधम् उद्दिश्य तदुच्चारणविध्यधीनः। न हि अध्ययनविधेरुक्तार्थतात्पर्यनिश्चयः अयम् अर्थावबोधम् उद्दिश्य तदुच्चारणविध्यधीनः यथाश्रुतविध्यन्तराभावात् तथाश्रुतविध्यन्तराभावात्। तो उच्चारणविध्यधीनं तस्य अर्थतात्पर्यनिश्चयः न भवति।
अस्यैव विधेर अपेक्षायाम आत्माश्रयापत्तेः किंतु केवल न्यायाधीन एव वक्तव्यम् तात्पर्यनिश्चयः न्यायाधीनं भवति। अतः तात्पर्यसिद्ध्यर्थम् अध्ययनविधेरर्थावबोधकफलकत्वकल्पनम् एतावत् अयुक्तम्। तात्पर्यसिद्ध्यर्थम् अध्ययनविधेरर्थावबोधफलकत्वं फलकत्वकल्पनम् इति एतत् तावत् अयुक्तम्। क्रमफलसंग्रहार्थं यदनेन शक्यं भावयितुं तद्भावयेदिति अध्ययनविध्यर्थपर्यवसानात् अध्ययनेन भावयितुं शक्यम् अर्थज्ञानम् अपि तद्भाव्यकोटौ अनुप्रविशेद इत्येतदपि युक्तम्। क्रमफलसंग्रहार्थं यत् यदनेन शक्यं भावयितुं तद्भावयेदिति अध्ययनविध्यर्थपर्यवसानात् अध्ययनेन भावयितुं शक्यम् अर्थज्ञानम् अध्ययनेन भावयितुम् अर्थज्ञानम् अध्ययनेन भावयितुम् अर्थज्ञानम् अध्ययनेन भावयितुम् अर्थज्ञानम् यद अनेन शक्यं भावयितुम् भावयेत इत्यदि अध्ययनविध्यर्थपर्यवसानात् अध्ययनेन भावयितुं शक्यम् अर्थज्ञानम् अपि तद्भाव्यकोटौ अनुप्रविशेद इति एतदप्युक्तम्। क्रमफलसंग्रहार्थं यदनेन शक्यं भावयितुं तद्भावयेदिति अध्ययनविध्यर्थपर्यवसानात् अध्ययनविधि अर्थपर्यवसानात् अध्ययनेन भावयितुं शक्यम् अर्थज्ञानम् अपि तद्भाव्यकोटौ अनुप्रवेशेत। फलसंग्रहार्थं क्रमफलसंग्रहार्थं यत् भावयितुं शक्यं तद् भावयेत् इति एक शक्यार्थः अपि भवति। तद्भाव्यकोटौ अनुप्रविशेत् इति एतदप्युक्तम्। द्वितीयः पक्षः आदौ भवदेव पक्षः भवदेवः यः तात्पर्यसिद्धिमेव अध्ययनविधेर्व्यवधारणकल्पकन्यायः तस्य मतं खण्डितं। द्वितीयं केवल तद्भावयेत् इति अध्ययन भावयितुं शक्यम् अर्थज्ञानं तद्भाव्यकोटौ अनुप्रविशेत् इत्यर्थम् अर्थभावना यद् भवति तज्जपस्तदर्थभावना इति यथा पातञ्जलानां मते भवति। भाव्यकोटौ अनुप्रवेशात् यत् स्वाध्यायविधिः विधेरर्थावबोधकफलकत्वम् और अर्थभावनं भवति तच्च अयुक्तम्। अनुष्ठानकालापेक्षितस्य समिद्यागादिस्मृतिक्रमस्य अध्ययनक्रमेण अध्ययनविधिफलाक्षरावाप्ति अनुनिष्पादयित्वा स्वतः संभवतु अध्ययनविधिफलत्वेन संग्राह्यत्वाभावात् तत्संग्रहार्थं यदनेन भावयितुं शक्यं तत्सर्वम् अनेन भावयेदिति अध्ययनविध्यर्थाङ्गीकारे अर्थज्ञानख्यातिलाभादीनाम् अर्थज्ञानवत् ख्यातिलाभादीनां चार्वाकापादित फलानामपि भाव्यकोटि अनुप्रवेश प्रसंगात्। ये चार्वाकेन घटं भित्त्वा पटं छित्त्वा कृत्वा रासवरोहणं किं वर्तते लोके प्रसिद्धो भव चार्वाकाणां सूत्रं वर्तते। प्रसिद्धिं लोके प्रसिद्धिं आप्नुयात्। तो यदि एवं भवति संभवतु अध्ययनफलत्वेनैव स्वसकृत संग्रहार्थं तो तत्र चार्वाककोटि तद्भाव्य किं भवति अनुष्ठानकालापेक्षितस्य समिद्यागादिस्मृतिक्रमस्य
अध्ययनगृहीत स्वाध्याय पाठक्रमेण अध्ययन विधि फलाक्षर अवाप्ति अनुनिष्पादितया फलाक्षरावाप्ति व्याप्ति अनुनिष्पादितया स्वतएव संभवतो अध्ययन विधि फलत्वेन संग्राह्यत्वाभावात् तत्संग्रहार्थं यदनेन भावयितुं शक्यं तत्सर्वं किं भवति तत् सर्वं अनेन भावयेदिति अध्ययन विधि अर्थांगीकारे यद् भावयितुं शक्यं तत् अनेन भावयेदिति अध्ययन विधि अर्थ अंगीकारे अर्थज्ञानवत् ख्यातिलाभादीनां चार्वाकापादितफलानामपि तत् अर्थज्ञानं यथा स्वाध्यायस्य फलं भवति तद्वद् न अक्षरग्रहणस्य स्वाध्यायस्य फलम् अर्थज्ञानं भवति तद्वत् ख्याति लाभ इत्यादीनां चार्वाकापादितफलानामपि तदभाव्यकोटि अनुप्रवेश प्रसंगात् तेषामपि लोकतः शोभते यस्य मुखं य इमं वेद आस्य प्रजायां वाजी जायत श्रौतलिङ्गतश्चाध्ययनाद्यनेन भावयितुं शक्यत्वावगमात् शोभते यस्य मुखं य एवं वेद इति किं वर्तते गर्भत्रिरात्र ब्राह्मणज्ञस्य तद्ज्ञानफलात् गर्भत्रिरात्र ब्राह्मणं येन ज्ञातं तस्य मुखं शोभते भाति च तपसि तपति च यशसा श्रिया किं अन्यत्रापि वर्तते दृष्टः श्रुतं भवति मदन्ति शोभायै मदन्तु शोभायै मदन्ति वा मदन्तु शोभायै एवं अस्य यः ब्राह्मणं गर्भत्रिरात्र ब्राह्मणं जानाति तस्य फलं भवति शोभते यस्य मुखं य एवं वेद अतीव प्रियदर्शनं भवति शिष्यैरुदवीक्षमाणत्वात् तस्य मुखं शोभत इति उपपादनं कृतमर्थवादाधिकरणे अनेन ख्यातेरध्ययनावाप्यत्वं लब्धम् आस्य प्रजायां वाजी जायत इति वेदानुमन्त्रणमन्त्रस्य अनुमन्त्रणमन्त्रस्य तद्ज्ञानफलानुवादः कुले सन्तताध्ययन श्रवणात् तद्ज्ञस्य प्रजासु मेधावी वेदविद् जायते सप्रतिग्रहाद् अन्नं माप्नोति इति तदुपपादनं कृतम् अनेन कैमुतिकन्यायेन यदि मुखं शोभते अन्नं प्राप्नोति किमुत साक्षात् अध्येतुर्धनलाभस्य अध्ययनावाप्यत्वं लब्धं विध्यन्तरापेक्षितं यद् भावयितुं शक्यम् इति विशेषतम् इति चेत् धनलाभोऽपि न तु अर्थज्ञानवत् कर्तुविधिभिः अपेक्षित एव ख्यातिरपि धनलम्भनद्वारा युज्यते तस्मात् अध्ययनविधेः तस्मात् इदानीं राद्धान्तितम् अध्येतव्य प्रत्यय उपात्त अक्षरावाप्तिफलकत्वम् एव युक्तम् तस्मात् अध्ययन विधेः तव्य प्रत्यय उपात्त अक्षरावाप्तिफलकत्वम् एव युक्तम् न चैवं सति स्वाध्यायस्य उद्देश्यत्वात् स्वीयत्व विशेषणा विवक्षा प्रसंगात् सर्वशाखानां अध्येतुम् अशक्यतया संकोचापेक्षात्वेन उद्देश्यस्यापि विशेषणसहिष्णुत्वात् यस्यो भावगुणी अनुगतो अभिनिस्रो चेत् पुनराधेयं तस्य प्रायश्चित्तिं निमित्तान्तरगतः विशेषभूतस्य अपि अग्नि उभयस्त्वस्य आधानेन अग्निद्वयोत्पादकस्वाभावेन एकस्य अग्नेरुत्पादयितुम् अशक्यतया विवक्षितत्वस्य पुनराधेयं मोदनवत् इत्यधिकरणे निर्णीतत्वात् यस्याग्नो भावगुणी अनुगतो
अभिनिस्रो चेत अभ्युदयात् वा पुनराधेयं तस्य प्रायश्चित्तिम। प्रायश्चित्ते यत् अग्निर्भवति तत् तस्य पुनः आधानं भवति किम्? अत्र तु श्वाभूते भवति। यद् कदाचित् सूर्यास्ते पूर्णाहुति न भवति और सूर्यं च अस्तं गतः, तदानीं श्वः पुनः अग्नयः आद्यन्ते, तत्र सर्वादौ प्रायश्चित्तिं जुहोति, तदनन्तरं पूर्ववत् तस्य अग्निहोत्रस्य प्रवर्तनं भवति। पुनराधेयमोदनवत् ओदनवत् पुनराधेय इत्यादिकरणे निर्णीतत्वात् अध्ययनमात्रवत् इति पुरुषार्थाधिकरण निर्णय तस्मात् अध्ययनमात्रवत् इति पुरुषार्थाधिकरण सूत्रस्थ सूत्र स्वारस्यात् च अत्र अस्यैव उपोद्बलकत्वेन युक्तं परावाप्तिफलकत्वमेव तद्यत् प्रत्ययस्य अर्थः भवति इति एतावता राधान्तितम्। ओम स्फटिकरजतवर्णं मौक्तिकीम् अक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे ददतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विदितविविधभूषं दक्षिणामूर्तिमीडे। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने प्रणमामि। नारायण। नमो नारायण। नारायण। दिवाकर महाभागा भगवान स्वस्थ क्यों?